श्रीवरदमूर्तये नमो नमः। ॐ लं नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारं सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तत्तो सृष्टति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं सत्तात्मं ब्रह्मपूर्वभुवस्वरो गणादि पूर्वमूर्त्यार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अरतेन्द्रवित्तं तारेण युक्तम् एतत्तमनुष्यरूपम् अकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्य